शान्ति शान्तिः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेष जाड्यापहा। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। प्रणवो धनुः क्षरो ह्यात्मा ब्रह्मतल्लक्ष्यमुच्यते अप्रमत्तेन वेद्धव्यं शरवत्तन्मयो भवेत्। हरिः ॐ शं नो मित्रः शं वरुणः शं नो भवत्यार्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। ईशावास्यमिदं सर्वं यत्किञ्च जगत्याञ्जगत् तेन त्यक्तेन भुञ्जीथाः मा घृतः कस्य स्वित्। मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सत्त्वोषधीः मधुनक्तम् उतोषसः मधुमत्पार्थिवं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पति मधुमानस्तु सूर्यः माध्वीर्गावो भवन्तु नः। आत्मानं रथिनं विद्धि शरीरं रथमेव तु बुद्धिं तु सारथिं विद्धि मनः प्रग्रहमेव च। इन्द्रियाणि हयान् आहुर्
विषयांस्तेषु गोचरान् आत्मेन्द्रियमनोयुक्तं भोक्तेत्याहुर्मनीषिणः। युवा स्यात् साधु युवाध्यायकः आशिष्ठो द्रदिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात्। शुक्लाम्बरधरं विष्णुं शशिवर्णचतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम् तत्त्वं पूखन् अपावृणु सत्यधर्माय दृष्टये। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत। शूरस्य धारा निशिता दुरत्यया दुर्गं पथस्तत् कवयो वदन्ति। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिः ओषधयः शान्तिः वनस्पतयः शान्तिः विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः। सत्येन लभ्यस्तपसा ह्येषात्मा सम्यक् ज्ञानेन ब्रह्मचर्येण नित्यम् अन्तः शरीरे ज्योतिर्मयो हि शुभ्रो यं पश्यन्ति यतः क्षीणदोषाः। सत्यमेव जयते नानृतम् सत्येन पन्था विततो देवयानः येनाक्रमन्ति ऋषयो ह्याप्तकामा यत्र तत् सत्यस्य परं निधानम्। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव शुभकार्येषु सर्वदा।